जय श्रीमन्नारायण। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ एकविंशोऽध्यायः। श्रीशुक उवाच वितथस्य सुतो मन्युर्व्रियत्क्षत्रो जयस्ततः महावीर्यो नरो गर्गः संकृतिस्तु नरात्मजः गुरुश्च रन्तिदेवश्च संकृतेः पाण्डुनन्दन रन्तिदेवस्य हि यश इह मुत्र च गीयते वियद्वित्तस्य ददतो लब्धं बुभुक्षतः निष्किञ्चनस्य धीरस्य सकुटुम्बस्य सीदतः व्यतीयुरष्टचत्वारिंशत् अहान्यपिबतः किल घृतपायसंयाबं तोयं प्रातरुपस्थितं कृच्छ्रप्राप्तकुटुम्बस्य चतुर्भ्यां जातवेपथोः अतिथिर्ब्राह्मणः काले भोक्तुकामस्य चागमत् तस्मै संव्यभजत् सोन्नम् आदृत्य श्रद्धयान्वितः हरिं सर्वत्र सम्पश्यन् स भुक्त्वा प्रययौ द्विजः अथान्यो भोक्ष्यमाणस्य विभक्तस्य महीपते विभक्तं व्यभजत् तस्मै वृषलाय हरिं स्मरन् या ते शूद्रे तमन्योगात् अतिथिः स्वभिरावृतः राजन्मे दीयताम् अन्नं सगणाय बुभुक्षते स आदृत्यावशिष्टं यद् बहुमानपुरस्कृतं तच्च दत्त्वा नमश्चक्रे स्वभ्यस्वपतये विभुः पानीयमात्रमुच्छेषं तच्चैकपरितर्पणं पास्यतः पुल्कसोऽभ्यागात् अपोदेय्यशुभस्य मे तस्य तां करुणां वाचं निशम्य विपुलश्रमां कृपया वृषसन्तप्त इदमाहामृतं वचः न कामयेऽहं गतिमीश्वरात् पराम् अष्टर्धियुक्तामपुनर्भवं वा आर्तिं प्रपद्येऽखिलदेहभाजाम् अन्तःस्थितो येन भवन्त्यदुःखाः क्षुत्रिट्श्रमो गात्रपरिश्रमश्च दैन्यं क्लमः शोकविषादमोहाः सर्वे निवृत्ताः कृपणस्य जन्तोर्जिजीविषोर्जीवजलार्पणान् मे इति प्रभास्य पानीयं म्रियमाणः पिपासया पुल्कसाया ददाद्धीरो निसर्गकरुणो नृपः तस्य त्रिभुवनाधीशा फलदा फलमिच्छताम् आत्मानं दर्शयाञ्चक्रुर्माया विष्णुविनिर्मिताः सवैतेभ्यो नमस्कृत्य निस्सङ्गो विगतस्पृहः वासुदेवे भगवती भक्त्या चक्रे मनः परम् ईश्वरालम्बनं चित्तं कुर्वतो नन्यराधसः मायागुणमयी राजन् स्वप्नवत् प्रत्यलीयत तत्प्रसङ्गानुभावेन रन्तिदेवानुवर्तिनः अभवन् योगिनः सर्वे नारायणपरायणाः गर्गाच्छिनिस्ततो गार्ग्यक्षत्रात् ब्रह्म ह्यवर्तत दुरितक्षयो महावीर्यात् तस्य त्रय्यारुणिः कविः पुष्करारुणिरित्यत्र ये ब्राह्मणगतिं गताः बृहत्क्षत्रस्य पुत्रो भूद्हस्ति यद्हस्तिनापुरम् अजमीढो द्विमीढश्च पुरुमीढश्च हस्तिनः अजमीढस्य वंश्यास्युः प्रियमेधादयो द्विजाः अजमीढाद् बृहदिषुस्तस्य पुत्रो बृहद्धनुः बृहत्कायस्ततस्तस्य पुत्र आसीज्जयद्रथः तत्सुतो विशदस्तस्य सेनजित् समजायत रुचिराश्वो दृढहनो कास्यो वत्सश्च तत्सुताः रुचिराश्वसुतः पार पृथुसेनस्तदात्मजः पारस्य तनयो नीपस्तस्य पुत्रशतं त्वभूत् सकृत्व्यां सुखकन्यायां ब्रह्मदत्तमजीजनत् स योगी कविभार्यायां विश्वक्सेनमदात्सुतं जैगीसभ्योपदेशेन योगतन्त्रं चकारः उदक्स्वनस्ततस्तस्मात् भल्लादो बार्हदीशवाः यवीनरो द्विमीढस्य कृतिमान् तत्सुतः स्मृतः नाम्ना सत्यधृतिर्यस्य दृढनेमिः सुपार्श्वकृत् सुपार्श्वात् सुमतिस्तस्य पुत्रः सन्नतिमान् ततः कृतिर्हिरण्यनाभादियो योगं प्राप्य जगौ स्म सट् संहिता प्राच्यसाम्नां वै नीपो युग्रायुधस्ततः तस्य क्षेम्य सुवीरोऽथ सुवीरस्य रिपुञ्जयः ततो बहुरथो नाम पुरुमीढो प्रजोऽभवत् नलिन्यामजमीढस्य नीलः शान्तिसुतस्ततः शान्तेषु शान्तिस्तत्पुत्रः पुरुजोर्कस्ततोऽभवत् भर्म्याश्वस्तनयस्तस्य पञ्चाशन्मुद्गलादयः यवीनरो बृहदिषु काम्पिल्यः सञ्जयः सुताः भर्म्याश्वप्राह पुत्रा मे पञ्चानां रक्षणाय हि विषयाणामलमिमे इति पञ्चालसंहिताः मुद्गलाद् ब्रह्मनिर्वृत्तं गोत्रं मौद्गल्यसंहितं मिथुनं मुद्गलाद् भार्म्याद् दिवोदासः पुमानभूत् अहल्या कन्यका यस्यां शतानन्दस्तु गौतमात् तस्य सत्यधृतिः पुत्रो धनुर्वेदविशारदः शरद्वान् तत्सुतो यस्मात् उर्वशी दर्शनात् किल सरस्तम्बे पतत्रेतो मिथुनं तदभुत्शुभं
तद्दृष्ट्वा कृपयाद्गृह्णात् सन्तनुर्मृगयां चरन् कृपः कुमारकन्या च द्रोणपत्न्यभवत् कृपी। हरिः ओम तत्सद्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे एकविंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ द्वाविंशोऽध्यायः। श्रीशुक उवाच मित्रेयुश्च दिवो दासाच्च वनस्तत्सुतो नृप। सुदासः स देवोऽथ सोमको जन्तुजन्मकृत्। तस्य पुत्रशतं तेषां यवीयान् पृषतः सुतः। द्रुपदो द्रौपदी तस्य धृष्टद्युम्नादयः सुताः। धृष्टद्युम्नादृष्टकेतुर्भार्म्या पञ्चालका इमे। योजमीडसुतो ह्यन्यऋक्षः संवरणस्ततः। तपत्यां सूर्यकन्यायां कुरुक्षेत्रपतिः कुरुः। परीक्षित्सुधनुर्जह्नुर्निषधास्वः कुरोः सुताः। सुहोत्रो भूत्सुधनुषश्च वनोत ततः कृति। वसुस्तस्योपरिचरो बृहद्रथमुखास्ततः। कुशाम्बमत्स्यप्रत्यग्रचेदीपाद्याश्च चेदीपाः। बृहद्रथात् कुशाग्रो भूद्ऋषभस्तस्य तत्सुतः। जज्ञे सत्यहितोपत्यं पुष्पवान् तत्सुतो जहुः। अन्यस्यां चापि भार्यायां सकले द्वे बृहद्रथात्। ते मात्रा बहिरुत्सृष्टे जरया चाभिसन्धिते। जीवजीवेति क्रीडन्त्या जरासन्धो भवत्सुतः। ततश्च सह देवो भूत्सोमापिर्यच्छ्रुतस्रवाः। परीक्षित अनपत्यो भूत्सुरथो नाम जाह्नवः। ततो विदुरथस्तस्मात् सार्वभौमस्ततोऽभवत्। जयसेनस्तत्तनयो राधिकोतो युतो ह्यभूत्। ततश्च क्रोधनस्तस्माद्देवातिथिरमुष्य च। ऋष्यस्तस्य दिलीपो भूत्प्रतीपस्तस्य चात्मजः। देवापि सन्तनुस्तस्य बाल्लीक इति चात्मजाः। पितृराज्यं परित्यज्य देवापिस्तु वनं गतः। अभवत्सन्तनु राजा प्राङ्महाविषसंज्ञितः। यं यं कराभ्यां स्पृशति जीर्णं यौवनमेति सः। शान्तिमाप्नोति चैवाग्र्यां कर्मणा तेन सन्तनुः। समाद्वादश तद्राज्ये नववर्ष यदा विभुः। सन्तनुर्ब्राह्मणैरुक्तः परिवेत्तायमग्रभुक्। राज्यं देह्यग्रजायासु पुरराष्ट्रविवृद्धये। एवमुक्तो द्विजैर्ज्येष्ठं छन्दयामास सोऽब्रवीत्। तन्मन्त्रिप्रहितैर्विप्रैर्वेदाद् बिभ्रंसितो गिरा। वेदवादातिवादान् वै तदा देवो ववर्षः। देवापिर्योगमास्थाय कलापग्राममाश्रितः। सोमवंशे कलौ नष्टे कृतादौ स्थापयिष्यति। बाल्लीकात् सोमदत्तो भूरिश्रवास्ततः। सलश्च सन्तनोरासीत् गङ्गायां भीष्म आत्मवान्। सर्वधर्मविदां श्रेष्ठो महाभागवतः कविः। वीरयूथाग्रणीर्येन रामोऽपि युधितोषितः। सन्तनोर्दासकन्यायां जज्ञे चित्राङ्गदः सुतः। विचित्रवीर्यश्चावरजो नाम्ना चित्राङ्गदो हतः। यस्यां पराशरात् साक्षात् अवतीर्णो हरेः कला। वेदगुप्तो मुनिः कृष्णो यतोऽहमिदमध्यगां। हित्वा स्वशिष्यान् पैलादीन् भगवान् बादरायणः। मह्यं पुत्राय शान्ताय परं गुह्यमिदं जगौ। विचित्रवीर्योऽथोवाह काशीराजसुते बलात्। स्वयंवरादुपानीते अम्बिकां बालिके उभे। तयोरासक्तहृदयो गृहीतो यक्ष्मणामृतः। क्षेत्रे प्रजस्य वै भ्रातुर्मात्रोक्तो बादरायणः। धृतराष्ट्रं च पाण्डुं च विदुरं चाप्यजीजनत्। गान्धार्यां धृतराष्ट्रस्य जज्ञे पुत्रशतं नृप।
तत्र दुर्योधनो ज्येष्ठो दुःसला चापि कन्यका शापान्मैथुनरुद्धस्य पाण्डो कुन्त्यां महारथाः जाता धर्मानिलेन्द्रेभ्यो युधिष्ठिरमुखास्त्रयः नकुलः सहदेवश्च माद्र्याम्ना सत्यदस्रयोः द्रौपद्यां पञ्चभ्यः पुत्रास्ते पितरो भवन् युधिष्ठिरात् प्रतिविन्ध्य श्रुतसेनो वृकोदरात् अर्जुनात् श्रुतकीर्तिस्तु शतानीकस्तु नाकुलिः सहदेवसुतो राजन् श्रुतकर्मा तथा परे युधिष्ठिरात् तु पौरव्यां देवकोऽथ घटोत्कचः भीमसेनात् हिडिम्बायां काल्यां सर्वगतस्ततः सहदेवात् सुहोत्रं तु विजयासूतपार्वती करेणुमत्यां नकुलो निरमित्रं तथार्जुनः इरावन्तम् उलूप्यां वै सुतायां बभ्रुवाहनं मणिपूरपतेः सोऽपि तत्पुत्रः पुत्रिकासुतः तव तातः सुभद्रायाम् अभिमन्युरजायत सर्वातिरथजिद्वीर उत्तरायां ततो भवान् परीक्षीणेषु कुरुषु द्रोणेर्ब्रह्मास्त्रतेजसा त्वं च कृष्णानुभावेन सजीवो मोचितोऽन्तकात् तवेमे तनयास्तात जनमे जयपूर्वकाः श्रुतसेनो भीमसेन उग्रसेनश्च वीर्यवान् जनमेजयस्त्वां विदित्वा तक्षकान्निधनं गतं सर्पान् वै सर्पयागाग्नौ सहोष्यतिरुषान्वितः कावशेयं पुरोधाय तुरं तुरगमेधयाट् समन्तात् पृथिवीं सर्वां जित्वा यक्षति चाध्वरैः तस्य पुत्रः शतानीको याज्ञवल्क्यात्रयीं पठन् अस्त्रज्ञानं क्रियाज्ञानं सौनकात् परमेष्यति सहस्रानीकस्तत्पुत्रस्ततश्चैवाश्वमेधजः असीमकृष्णस्तस्यापि नेमिचक्रस्तु तत्सुतः गजाह्वये हृते नद्या कौसाम्ब्यां साधु वत्स्यति उक्तस्ततश्चित्ररथस्तस्मात् कविरथः सुतः तस्माच्च वृष्टिमान् तस्य सुषेणोऽथ महीपतिः सुनीतस्तस्य भविता नृचक्षुर्यत्सुखी नलः परिप्लवसुतस्तस्मान् मेधावी सुनयात्मजः नृपञ्जयस्ततो दुर्वस्तिमिस्तस्मात् जनिष्यति तिमिर्बृहद्रथस्तस्मात् शतानीकस्सु दासजः शतानीकात् दुर्दमनस्तस्यापत्यं वही नरः दण्डपाणिर्निमित्तस्य क्षेमको भविता नृपः ब्रह्मक्षत्रस्य वै प्रोक्तो वंशो देवर्षिसत्कृतः क्षेमकं प्राप्य राजानं संस्थां प्राप्स्यति वै कलौ अथ मागधराजानो भवितारो वदामि ते भविता सहदेवस्य मार्जारिर्यच्छ्रुतस्रवाः ततो युतायुतस्यापि निरमित्रोऽथ तत्सुतः सुनक्षत्रात् बृहत्सेनोऽथ कर्मजित् ततस्त्रितञ्जयाद् विप्रशुचिस्तस्य भविष्यति क्षेमोऽथ सुब्रतस्तस्मात् धर्मसूत्रः समस्ततः द्युमत्सेनोऽथ सुमतिः सुबलो जनिता ततः सुनीतः सत्यजित् अथ विश्वजित् यद्रिपुञ्जयः बार्हद्रथाश्च भूपाला भाव्याः साहस्रवत्सरम् हरिः ओम तत्सत् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे द्वाविंशोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ त्रयोविंशोऽध्यायः श्रीशुक उवाच अनोस्सभानरश्चक्षु परोक्षश्च त्रयःसुताः सभानरात् कालनरः सृञ्जयस्तत्सुतस्ततः जनमेजयस्तस्य पुत्रो महाशीलो महामनाः उशीनरस्तितिक्षुश्च महामनसात्मजौ शिविर्वनः समिर्दक्षश्चत्वारो सीनरात्मजाः वृषादर्भः सुवीरश्च मद्रः कैकेयात्मजाः
शिवेश्चत्वार एवासन्ति दीक्षोश्च रुषद्रथः ततो हेमोऽथ सुतपा बलिः सुतपसोऽभवत् अङ्गभङ्गकलिङ्गाद्याः सुम्हपुण्ड्रान्ध्रसंहिताः जज्ञिरे दीर्घतमसो बले क्षेत्रे महीक्षितः चक्रुस्वनाम्ना विषयान् षडिमान् प्राच्यकांश्च ते खनपानोऽङ्गतो जज्ञे तस्माद्दिविरथस्ततः सुतो धर्मरथो यस्य जज्ञे चित्ररथो प्रजाः रोमपाद इति ख्यातस्तस्मै दशरथः सखा शान्तां स्वकन्यां प्रायच्छदरिस्य शृङ्ग उवाहतां देवे वर्षति यं राम आनिन्युर्हरिणीसुतं नाट्यसङ्गीतवादित्रैर्विभ्रमालिङ्गनार्हणैः चतुराज्ञो नपत्यस्य निरूप्येष्टिं मरुत्वतः प्रजामदाद्दशरथो येन लेवे प्रजाः चतुरङ्गो रोमपादात् पृथुलाक्षस्तु तत्सुतः बृहद्रथो बृहत्कर्म बृहद्भानुश्च तत्सुताः आद्याद् बृहन्मनास्तस्मात् जयद्रथ उदाहृतः विजयस्तस्य सम्भूत्यां ततो धृतिरजायत ततो धृतव्रतस्तस्य सत्कर्माधिरथस्ततः योऽसौ गङ्गातटे क्रीडन् मञ्जूषान्तर्गतं शिशुं कुन्त्यापविद्धं कानीनम् अनपत्यो करोत्सुतं वृषसेनसुतस्तस्य कर्णस्य जगतीपतेः द्रुह्योश्च तनयो बभ्रुः सेतुस्तस्यात्मजस्ततः आरब्धस्तस्य गान्धारस्तस्य धर्मस्ततो धृतस्य दुर्मनास्तस्मात् प्रचेताः प्राचितसंशतं म्लेच्छाधिपतयो भुवन् उदीचीं दिशमाश्रिताः तुर्वसोश्च सुतो बह्निर्भर्गोऽथ भानुमान् त्रिभानुस्तत्सुतोऽस्यापि करन्धम उदारधीः मरुतस्तत्सुतो पुत्रं पौरवमन्वभूत् दुष्यन्तः स पुनर्भेजे स्वं सम्राज्यकामुकः ययातिर्ज्येष्ठपुत्रस्य यदुर्वंशं नरर्षभ वर्णयामि महापुण्यं सर्वपापहरं नृणां यदुर्वंशं नरः श्रुत्वा सर्वपापैः प्रमुच्यते यत्रावतीर्णो भगवान् परमात्मा नराकृतिः यदोः सहस्रजित्क्रोष्टा नलोरिपुरिति श्रुताः चत्वारः सूनवस्तत्र शतजित् प्रथमात्मजः महाहयो वेणुहयो हैहयश्चेति तत्सुताः धर्मस्तु हैहयसुतो नेत्रः कुन्तेः पिता ततः सुहञ्जिरभवत् कुन्तिर्महिष्मान् भद्रसेनकः दुर्मदो भद्रसेनस्य धनकः कृतवीर्यसूः कृताग्निः कृतवर्मा च कृतौजा धनकात्मजाः अर्जुनः कृतवीर्यस्य सप्तद्वीपेश्वरो भवत् दत्तात्रेयाधरेरंसात् प्राप्तयोगमहागुणः न नूनं कार्तवीर्यस्य गतिं यास्यन्ति पार्थिवाः यज्ञदानतपो योगश्रुतवीर्यजयादिभिः 85सहस्राणि ह्यव्याहतबलः समाः अनष्टवित्तस्मरणो बुभुजे छय्यषड्वसु तस्य पुत्रसहस्रेषु पञ्चैवोर्वरिता मृधे जयध्वजः शूरसेनो वृषभो मधुरूर्जितः जयध्वजात्तालजङ्गस्तस्य पुत्रशतं त्वभूत् क्षत्रं यत्तालजङ्गाख्यम् और्वतेजोपसंहृतं तेषां ज्येष्ठो वीतिहोत्रो वृष्णिपुत्रो मधो स्मृतः तस्य पुत्रशतं त्वासित् वृष्णिज्येष्ठं यतः कुलं माधवा वृष्णयो राजन् यादवाश्चेति संहिताः यदुपुत्रस्य च क्रोष्टो पुत्रो वृजिनवान्ततः स्वाहिस्ततो ऋषे कुर्वै तस्य चित्ररथस्ततः शशबिन्दुर्महायोगी महाभोजो महानभूत् 14 महारत्नश्चक्रवर्त्यपराजितः तस्य पत्नी सहस्राणां दशानां सुमहायशाः 10,00,000 पुत्राणां तास्वजी जनत तेषां तु षट्प्रधानानां पृथुस्रवसात्मजः धर्मो नामोसना तस्य हयमेधशतस्य याट् तत्सुतो रुचकस्तस्य 50 आत्मजाः शृणु पुरुजितरुक्मरुक्मेषु पृथुज्यामगसंहिताः ज्यामगस्त्वप्रजोप्यन्यां भार्यां शैव्यापतिर्वयात् नाविन्दत्शत्रुभवनात् भोज्यां कन्या महारसीत् रथस्थां तां निरीक्ष्याः शैव्यापतिममर्षिता केयं कुहकमत्स्थानं रथमारोपितेति वै स्नुषा तवेत्यभिहिते स्मयन्ती पतिमब्रवीत् अहं बन्ध्या सपत्नी च स्नुषा मे युज्यते कथं जनयिष्यसि यं राज्ञी तस्येयम् उपयुज्यते अन्वमोदन्त तद्विश्वे देवाः पितर एव च शैव्या गर्भमधात् काले कुमारं सुशुभे शुभं सविदर्भ इति प्रोक्त उपयेमे स्नुषां सतीं हरिः ओम तत्सत् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे यदुवंशानुवर्णने 23 श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने
प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण, गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। ॐ नमो भगवते वासुदेवाय। अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच तस्यां विदर्भो जनयत्पुत्रो नाम्ना कुशक्रथौ, तृतीयं रोमपादं च विदर्भकुलनन्दनं। रोमपादसुतो बभ्रुर्बभ्रो कृतिरजायत, उशिकस्तत्सुतस्तस्माच्चेदिश्चैद्यादयो नृप। क्रथस्य कुन्तिः पुत्रो भूद्धृष्टिस्तस्याथ निर्वृतिः, ततो दशार्हो नाम्ना भूत्तस्य व्योमसुतस्ततः। जीमूतो विकृतिस्तस्य यस्य भीमरथस्सुतः, ततो नवरथः पुत्रो जातो दशरथस्ततः। करम्भिः शकुने पुत्रो देवरातस्तदात्मजः, देवक्षत्रस्ततस्तस्य मधुकुर्वशादनुः। पुरुहोत्रस्त्वनोः पुत्रस्तस्यायुः सात्वतस्ततः, भजमानो भजिर्दिव्यो वृष्णिर्देवावृधोऽन्धकः। सात्वतस्य सुताः सप्त महाभोजश्च मारिष, भजमानस्य निम्लोचिः किङ्किणो दृष्टिरेव च। एकस्यामात्मजा पत्न्याम् अन्यस्यां च त्रयः सुताः, शताजिच्च सहस्राजित् अयुताजिदिति प्रभो। बभ्रुर्देवावृधसुतस्तयोः श्लोकौ पठन्त्यमुः, यथैव शृणुमो दूरात् सम्पश्यामस्तथान्तिकात्। बभ्रुश्रेष्ठो मनुष्याणां देवैर्देवावृधः समः, पुरुषा पञ्चषष्टिश्च षट्सहस्राणि चाष्ट च। ये मृतत्वमनुप्राप्ता बभ्रुर्देवावृधादपि, महाभोजोऽपि धर्मात्मा भोजा आसन् तदन्वये। वृष्णैः सुमित्रः पुत्रो भूद्युधाजिच्च परन्तप, शनिस्तस्य न मित्रश्च निम्नो भूदनमित्रतः। सत्राजितः प्रसेनश्च निम्नस्याप्यासतुः सुतौ, अनमित्रसुतो योऽन्यः शनिस्तस्याथ सत्यकः। युयुधानः सात्यकीर्वै जयस्तस्य कुणिस्ततः, युगन्धरो न मित्रस्य वृष्णिपुत्रो परस्ततः। स्वफल्कश्चित्ररथश्च गान्धिन्यां च स्वफल्कतः, अक्रूरप्रमुखा आसन् पुत्रा द्वादश विश्रुताः। आसङ्गः सारमेयश्च मृदुरो मृदुविद्गिरिः, धर्मवृद्धः सुकर्मा च क्षेत्रोपेक्षोरिमर्दनः। शत्रुघ्नो गन्धमादश्च प्रतिबाहुश्च द्वादश, तेषां स्वसा शुचिराख्या द्वावक्रूरसुतावपि। देववान् उपदेवश्च तथा चित्ररथात्मजाः, पृथुर्विदुरथाद्याश्च बहवो वृष्णिनन्दनाः। कुकुरो भजमानश्च शुचिः कम्बलबर्हिषः, कुकुरस्य सुतो बह्निर्विलोमातनयस्ततः। कपोतरोमा तस्यानुः सखा यस्य च तुम्बुरुः, अन्धको दुन्दुभिस्तस्माद् अरिद्योतः पुनर्वसुः। तस्याहुकश्चाहुकी च कन्या चैवाहुकात्मजौ, देवकश्चोग्रसेनश्च चत्वारो देवकात्मजाः। देववान् उपदेवश्च सुदेवो देववर्धनः, तेषां स्वसारः सप्तासन् धृतदेवादयो नृप। शान्तिदेवोपदेवा च श्रीदेवा देवरक्षिता, सहदेवा देवकी च वसुदेव उपाहताः। कंसः सुनामान्यग्रोधः कङ्कः शङ्कुसुस्तथा, राष्ट्रपालोऽथ सृष्टिश्च तुष्टिमानौग्रसेनयः। कंसा कंसवती कङ्का शूरभूराष्ट्रपालिका, उग्रसेन दुहितरो वसुदेवानुजस्त्रियः। शूरो विदुरथादासीत् भजमानः सुतस्ततः, शनिस्तस्मात् स्वयं भोजो हृदिकस्तत्सुतो मतः। देवबाहुः शतधनुः कृतवर्मेति तत्सुताः, देवमीढस्य शूरस्य मारिषा नाम पत्न्यभूत्। तस्यां स जनयामास दशपुत्रान् कल्मषान्, वसुदेवं देवभागं देवस्रवसमानकं। सृञ्जयं श्यामकं कङ्कं समीकं वत्सकं वृकं, देवदुन्दुभयो नेदुरानकायस्य जन्मनि। वसुदेवं हरे स्थानं वदन्त्यानकदुन्दुभिं,
पृथा च श्रुतदेवा च श्रुतकीर्तिश्रुतस्रवाः राजाधिदेवी चैतेषां भगिन्यः पञ्चकन्यकाः कुन्ते सख्यु पिता सूरो यपुत्रस्य पृथा मदात् शापदुर्वाससो विद्यां देवहूतिं प्रतोषितात् तस्या वीर्यपरीक्षार्थम् आजुहावरविं शुचिं तदैवोपागतं देवं वीक्ष्य विस्मितमानसा प्रत्ययार्थं प्रयुक्ता मे याहि देव क्षमस्व मे अमोघं दर्शनं देवी आदित्ये त्वयि चात्मजं योनिर्यथा न दुष्येत कर्ताहं तेषु मध्यमे इति तस्यां साधाय गर्भं सूर्यो दिवं गतः सद्यः कुमारः सञ्जज्ञे द्वितीय इव भास्करः तं सात्यजन्नदीतो ये कृच्छ्राल्लोकस्य बिभ्यति प्रपितामहस्तामुवाह पाण्डुर्वै सत्यविक्रमः श्रुतदेवां तु कारुषो वृद्धशर्मा समग्रहीत् यस्यामभूद्दन्तवक्त्र ऋषिसप्तोदिते सुतः कैकेयो दृष्टकेतुश्च श्रुतकीर्तिमविन्दत सन्तर्दनादयस्तस्य पञ्चाशन् कैकयाः सुताः राजादिदेव्यामावन्त्यो जयसेनो जनिष्ठः दमघोषश्चेदिराजः श्रुतस्रवसमग्रहीत् शिशुपालसुतस्तस्या कथितस्तस्य सम्भवः देवभागस्य कंसायां चित्रकेतुबृहद्बलौ कंसवत्यां देवस्रवसः सुवीर इषुमान् तथा कङ्कायामानकाज्जातः सत्यजित्पुरुजित् तथा सृञ्जयो राष्ट्रपाल्यां च वृषदुर्मर्षणादिकान् हरिकेशहिरण्याक्षौ शूरभूम्यां च श्यामकः मिश्रकेश्यामप्सरसि वृकादीन् वत्सकस्तथा तक्षपुष्करशालादीन् दुर्वार्क्ष्यां वृका दधे सुमित्रार्जुनपालादीन् समीकात्तु सुदामिनी कङ्कश्च कर्णिकायां वैरितधामजयावपि पौरवीरोहिणी भद्रा मदिरा रोचना इला देवकी प्रमुखा आसन् पत्न्या आनकदुन्दुभेः बलं गदं सारणं च दुर्मदं विपुलं ध्रुवं वसुदेवस्तु रोहिण्यां कृतादीन् उदपादयत् सुभद्रो भद्रवाहश्च दुर्मदो भद्र एव च पौरव्यास्तनया ह्येते भूताद्या द्वादशाभवन् नन्दोपनन्दकृतकः शूराद्या मदिरात्मजाः कौसल्याकेशिनं त्वेकम् असूतकुलनन्दनं रोचनायामतो जाता हस्तहेमाङ्गदादयः इलायामुरुबल्कादीन् यदुमुख्या न जीजनत विपृष्ठो धृतदेवायाम् एक आनकदुन्दुभेः शान्तिदेवात्मजा राजन् श्रमप्रतिश्रुतादयः राजानः कल्पवर्षाद्या उपदेवासुता दश वसुहंसशुभं साद्या श्रीदेवायास्तु षट्सुताः देवरक्षितया लब्धा नवचात्रगदादयः वसुदेवसुता नष्टा वाददे सह देवया पुरविश्रुतमुख्यांस्तु साक्षात् धर्मो वसूनिव वसुदेवस्तु देवक्याम् अष्टपुत्रा न जीजनत कीर्तिमन्तं सुषेणं च भद्रसेनमुदारधीः ऋजुं सम्मर्दनं भद्रं सङ्कर्षणमहीश्वरम् अष्टमस्तु तयोरासीत् स्वयमेव हरिः किल सुभद्रा च महाभागा तव राजन् पितामही यदा यदेह धर्मस्य क्षयो वृद्धिश्च पाप्मनः तदा तु भगवान् ईश आत्मानं सृजते हरिः न यस्य जन्मनो हेतु कर्मणो वा महीपते आत्ममायां विनेशस्य परस्य द्रष्टुरात्मनः यन्मायाचेष्टितं पुंसस्थित्युत्पत्त्यप्ययाय हि अनुग्रहस्तन्निवृत्तेरात्मलाभाय चेष्यते अक्षोहिणीनां पतिभिः असुरैर्नृपलाञ्छनैः भुवाक्रम्यमाणाय अभाराय कृतोद्यमः कर्माण्यपरिमेयाणि मनसापि सुरेश्वरैः स सङ्कर्षणश्चक्रे भगवान् मधुसूदनः कलौ जनिष्यमाणानां दुःखशोकतमोनुदम् अनुग्रहाय भक्तानां सुपुण्यं व्यतनोद्यशः यस्मिन् सत्कर्णपीयूषे यशस्तीर्थवरे सकृत श्रोत्राञ्जलिरुपस्पृश्य धुनुते कर्मवासनां भोजवृष्ट्यन्दकमधु शूरसेन दशार्हकैः श्लाघनीये हितः सस्वत्कुरु सृञ्जय पाण्डुभिः स्निग्धस्मितेक्षितोदारैर्वाक्यैर्विक्रमलीलया नृलोकं रमयामास मूर्त्या सर्वाङ्गरम्यया यस्याननं मकरकुण्डलचारुकर्णभ्राजत्कपोलसुभगं सविलासहासं नित्योत्सवं न तत्रिपुरदृशिभिः पिबन्त्यो नार्यो नराश्च मुदिताः कुपिता निमेश्च जातो गतः पितृगृहात् व्रजमेदितार्थो हत्वा रिपून् सुतशतानि कृतोरुदारः उत्पाद्यतेषु पुरुषः क्रतुभिः समीजे आत्मानमात्मनिगमं प्रथयन् जनेषु
पृथिव्याः स वै गुरुभरं क्षपयन् कुरूणाम् अन्तः समुत्थकलिना युधि भूपचम्बः दृष्ट्या विधूय विजये जयमुद्विघोष्य प्रोच्युद्धवाय च परं समगात् स्वधाम पृथिव्याः स वै गुरुभरं क्षपयन् कुरूणाम् अन्तः समुत्थकलिना युधि भूपचम्बः दृष्ट्या विधूय विजये जयमुद्विघोष्य प्रोच्योद्धवाय च परं समगात् स्वधाम। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे वैयासिक्यां अष्टादशसाहस्र्यां पारमहंस्यां संहितायां नवमस्कन्धे श्रीसूर्यसोमवंशानुकीर्तने यदुवंशानुकीर्तनं नाम चतुर्विंशोऽध्यायः इति नवमस्कन्धः समाप्तः। हरिः ओम तत्सत्। श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय श्रीमन्नारायण। रघुपति राघव राजा राम पतित पावन सीताराम। रघुपति राघव राजा राम पतित पावन सीताराम। सीताराम जय सीताराम भज प्यारे मन सीताराम। सीताराम जय सीताराम भज प्यारे मन सीताराम। रघुपति राघव राजा राम पतित पावन सीताराम। जानकी वल्लभ सीताराम दशरथ नंदन राजा राम। जानकी वल्लभ सीताराम दशरथ नंदन राजा राम। रघुपति राघव राजा राम पतित पावन सीताराम। रघुपति राघव राजा राम पतित पावन सीताराम।
पावना